सर्वसाधनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। शरणं शरणं मम। शरणं शरणं मम। सदा विषयकामस्य देहारामस्य शरणं वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम। शरणं शरणं मम। शरणं शरणं मम। विस्मृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसार सिन्धुभग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमसत् श्रीकृष्ण शरणं मम। संसार सिन्धुभग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमसत् श्रीकृष्ण शरणं मम। शरणं मम। शरणं मम। शरणं मम। शरणं मम। विवेकधैर्यभक्त्यादिरहितस्य निरन्तरम् विरुद्धकरणासक्तेः श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुख्यहितसन्मतेः इन्द्रियाश्वगृहीतस्य श्रीकृष्ण शरणं
मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्ण शरणं मम सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम शरणं शरणं मम शरणं शरणं मम सदा विषयकामस्य देहारामस्य शरणं वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम शरणं शरणं मम शरणं शरणं मम
सर्वसाधनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। शरणं मम शरणं मम सदा विषयकामस्य देहारामस्य शरणं वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम। शरणं मम शरणं मम। विस्मृतस्वीयधर्मस्य कर्ममोहे
भक्त्यादिरहितस्य निरन्तरम् विरुद्धकरणासक्तेः श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुख्यहितसन्मतेः इन्द्रियाश्वगृहीतस्य श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुख्यहितसन्मतेः इन्द्रियाश्वगृहीतस्य श्रीकृष्ण शरणं मम। शरणं मम शरणं मम शरणं मम शरणं मम। एतदष्टकपाठेन ध्येतदुक्तार्थभावना निजाचार्यपदाम्भोजसेवको दैन्यमाप्नुयात् इति हरिदासवर्यविरचितं श्रीकृष्ण शरणमष्टकं सम्पूर्णम्। शरणं ननन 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 शरणं सर्वसाधनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। शरणं मम शरणं मम शरणं मम शरणं मम। सदा विषयकामस्य देहारामस्य शरणं वथा
श्रीकृष्ण शरणं मम संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम शरणं मम शरणं मम विस्मृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम संसारसिन्धुभग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमसत् श्रीकृष्ण शरणं मम संसारसिन्धुभग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमसत् श्रीकृष्ण शरणं मम शरणं मम शरणं मम शरणं मम शरणं मम विवेकधैर्यभक्त्यादिरहितस्य निरन्तरम् विरुद्धकरणासक्तेः श्रीकृष्ण शरणं मम विषयाक्रान्तदेहस्य वैमुख्यहितसन्मतेः इन्द्रियाश्वगृहीतस्य श्रीकृष्ण शरणं मम विषयाक्रान्तदेहस्य वैमुख्यहितसन्मतेः इन्द्रियाश्वगृहीतस्य श्रीकृष्ण शरणं मम शरणं मम शरणं मम शरणं मम शरणं मम
भाति सन् मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्ण शरणं मम सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम शरणं शरणं मम शरणं शरणं मम सदा विषयकामस्य देहारामस्य शरणं वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम संसार सर्वदुष्टस्य धर्मं भ्रष्टस्य दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्ण शरणं मम शरणं शरणं मम शरणं शरणं मम विस्मृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम संसार सिन्धु भग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमसत् श्रीकृष्ण शरणं मम संसार सिन्धु भग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमसत् श्रीकृष्ण शरणं मम शरणं मम शरणं मम शरणं मम शरणं मम विवेकधैर्यभक्त्यादिरहितस्य निरन्तरम् विरुद्धकरणासक्तेः श्रीकृष्ण शरणं मम विषयाक्रान्तदेहस्य वैमुख्यहितसन्मतेः इन्द्रियाश्वगृहीतस्य श्रीकृष्ण शरणं मम विषयाक्रान्त